पश्यति पुत्रं पश्यति पौत्रं प्रप्रजया योजेन एवं वेद श्रेष्ठानि श्रेष्ठानि द्रव्याणि द्रव्याणि धेहि चित्तिं दक्षस्य सुभगत्वं सुभगत्वमस्मि सुभगत्वमिति सुभगत्वम् अस्मीत्यस्मि पूर्णं वरिष्ठम् अरिष्टं तनूनां स्वात्मानं राजसुदिनत्वं सुदिनत्वमन्धात् सुदिनत्वमिति सुदिनत्वम् अन्धात् महते सौभागाय सौभागाय सत्यं सत्यं तेषाभ्यां महिमानं महिमानाम् इंद्रियमिति इंद्रियम् अस्मान्सु स्विन्द्रावरुण इंद्रावरुणा घृतश्चुतस्त्रिभिः घृताश्चुतः त्रिभिः स्वात्तेभिरवदम् अवदं शुभः सुभत्पति पति इति पति एष विश्ववित् पवते मनीषी सोमो विश्वस्य भवानस्य राजा राजेति राजा द्रप्साङ्गे ये रजन् विदधेष्विन्दोः इन्दुर्वि वारमव्यं समयाति अतियाति यातीति याति ओम स्वस्ति विनय ओम अनाधृष्टावरस्तादग्नेराधे बच्च आयुर्मेदाः पुत्रवादे दक्षिणदगिन्द्रस्याधे पत्ये प्रजां मेदाः